श्रीगुरुभ्यो नमः। अयि विद्वद्वरेण्याः प्राचार्याः कालूरी हनुमन्तराववर्याः विभूषितनानाशास्त्ररत्नरूपाः धर्मशास्त्रादिविषये नदीष्णाः औषधनिर्माणशास्त्रपरमविज्ञानगहनगवेषण प्राप्तविद्यावारिधयः सुदीर्घाध्यापनप्रशासकीय अनुभवसम्पन्नाः भौतिकविज्ञानविशारदाः वाल्मीकीयरामायणव्यासप्रणीतमहाभारतगम्भीररहस्यनिधिमन्थनलब्ध रामायणमहाभारतसारविवेकप्रणेतारः सीताहरणसीताग्निप्रवेशादि अनेकपवित्रकाव्यकर्तारः आङ्ग्लनाट्यजगन्मुकुटमणेः शेक्स्पियर् महाकवेः त्रयाणां सुप्रसिद्धनाटकानां संस्कृते परमरमणीयरुद्यानुवादेन शेक्स्पियर् नाटकत्रयम् इति ग्रन्थरूपेण प्रदर्शितविलक्षणप्रतिभाः संस्कृततेलुगुभाषाव्याकरणविशारदाः नानानिबन्धकाव्यसङ्ग्रहप्रकाशनविभूषितवाङ्मयाः औषधशास्त्रेण सह अमृतरूपी संस्कृतशास्त्रस्य अपूर्वसमन्वयविधायकाः ज्येष्ठविद्वज्जनशिरोमणयः प्राचार्याः कालूरी हनुमन्तरावमहाभागाः कविकुलगुरुकालिदाससंस्कृतविश्वविद्यालयेन अस्मिन् मङ्गलमये वर्षे ज्येष्ठसंस्कृतविद्वत्संवर्गे महाकविकालिदाससंस्कृतवृत्तिराष्ट्रियपुरस्कारेण सादरं सम्माननीक्रियन्ते।